श्री आद्यास्तोत्रम्। ब्रह्मोवाच। शृणु वत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलम्। या पठे सततं भक्त्या स एव विष्णुवल्लभः। मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। द्वौ मासौ बन्धनामुक्ति विप्रवक्त्रा श्रुतं यदि। व्रतवत्सा जीववत्सा षण्मासं श्रवणं यदि। नौकायां संकटे युद्धे पठनाज्जयमाप्नुयात्। लिखित्वा स्थापयेद्गेहे नाग्निचौरभयं क्वचित्। राजस्थाने जयी नित्यं प्रसन्ना सर्वदेवता। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला। इन्द्राणि अमरावत्या अम्बिका वरुणालये। यमालये कालरूपा कुबेरा भवने शुभा। महानन्दाग्निकोणे च वायव्यां रगवाहिनी। नैऋत्यां रक्तदन्ता च ईशान्यां शूलधारिणी। पाताले वैष्णवीरूपा सिंहले देवमोहिनी। सुरसा च मणिद्वीपे लङ्कायां भद्रकालिका। रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे। विरजा औड्रदेशे च कामाख्या नीलपर्वते। कालिका वङ्गदेशे च अयोध्यायां महेश्वरी। वाराणस्यामन्नपूर्णा गयाक्षेत्रे गयेश्वरी। कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा। द्वारिकायां महामाया मथुरायां महेश्वरी। सुधा त्वं सर्वभूतानां वेला त्वं सागरस्य च। नौमी शुक्लपक्षस्य कृष्णस्यैकादशी परा। दक्षसा दुहिता देवी दक्षयज्ञविनाशिनी। रामस्या जानकी त्वं हि रावणध्वंसकारिणी। चण्डमुण्डावधे देवी रक्तबीजविनाशिनी। निशुम्भशुम्भमथनी मधुकैटभघातिनी। विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा। आद्यास्तविमं पुण्यं ज्ञापठे सततं नरः। सर्वज्वरभयं न स्यात् सर्वव्याधिविनाशनं। कोटितीर्थफलं तस्य लभते नात्र संशयः। जया मे चाग्रता पातु विजया पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे सिंहवाहिनी। शिवदूती उग्रचण्डा प्रत्यङ्गे परमेश्वरी। विशालाक्षी महामाया कौमारी शङ्खिनी शिवा। चक्रिणी जयदात्री च रणमत्ता रणप्रिया। दुर्गा जयन्ती काली च भद्रकाली महोदरी। नारसिंही च वाराही सिद्धिदात्री सुखप्रदा। भयङ्करी महारौद्री महाभयविनाशिनी। इति श्री आद्यास्तोत्रं सम्पूर्णम्।